आचार्यमतेन विरचिते अस्मिन् काव्यप्रकाशग्रन्थे साहित्यशास्त्रस्य सर्वेपि विषयाः सम्यक् विचारिताः भवन्ति। तत्र प्रायशः अस्मिन् काव्यप्रकाशे वृत्तानि परित्यज्य छन्दः त्यक्त्वा एवं नाटकविषये दशरूपके बहुभिः पठ्येत। तर्हि नाट्यविषये ये भेदाः ये विषयाः वर्तन्ते तान् परित्यज्य अन्ये सर्वेपि विषयाः अत्र विचारिताः सन्ति। काव्यप्रकाशः नाम काव्यस्य प्रकाशनम् अनेन ग्रन्थेन क्रियते। इदं पठित्वा एव काव्यं पठनीयं वा, अनेन काव्यं प्रकाश्यते इति उच्यते। काव्यप्रकाशः भवति अयं ग्रन्थः। तथा च अस्य ग्रन्थस्य पठनानन्तरमेव रघुवंशादिकाव्यं पठनीयं वा इति प्रश्ने एवं यदि पठ्यते चेत् वरं भवति। परन्तु प्रधानतया अत्र काव्यस्य पठनार्थम् अयं ग्रन्थः नास्ति, काव्यरचनार्थं। काव्यं किञ्चित् कर्तव्यं चेत् तर्हि काव्यस्य ज्ञानम् अपेक्षते। काव्यं नाम किं, काव्यस्य प्रयोजनं किं, काव्यस्य कारणानि कानि, काव्यस्य भेदाः के, एते सर्वेपि ज्ञातव्याः भवन्ति। वस्तुगत्या अस्माभिः सर्वेषु शास्त्रेषु इदं ज्ञायते, इदं ज्ञातुं शक्यते अथवा द्रष्टुं शक्यते। सर्वेषु शास्त्रेषु प्रधानतया कश्चन सिद्धान्तविषयः स्यात्, तस्यैव विवरणात्मकं भवति सर्वं शास्त्रम्। यथा इदानीम् उदाहरणतया न्यायशास्त्रे सप्तपदार्थाः इति प्रथमवाक्ये द्रव्य गुण कर्म सामान्य विशेष समवायाभावाः सप्तपदार्थाः। तर्हि एतेषां सप्तपदार्थानां निरूपणमेव भवति सम्पूर्णग्रन्थः। अनन्तरं किम् उच्यते, तत्र द्रव्याणि। तर्हि द्रव्यं नाम किं, द्रव्याणि कानि भवन्ति, द्रव्यम्। अनन्तरं गुणः, द्रव्य गुण कर्म। तत्र पुनः अनेके विषयाः चर्चिताः भवन्ति। तथा च प्रधानविषयः कश्चन वर्तते, तम् आधारीकृत्य अग्रे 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 ग्रन्थः चलति। तद्वदेव अत्रापि अस्माकम् अत्र यत्र कुत्र वा भवतु सामान्यतया एते विषयाः चर्च्यन्ते। अत्र काव्यप्रकाशेऽपि काव्यस्वरूपं किम् इति प्रारभ्य तत्सम्बद्धाः सर्वे विषयाः विचार्यन्ते। इदानीम् अस्य पक्षे नाम काव्यप्रकाशकाराणां पक्षे शब्दार्थौ काव्यम् इति अग्रे उच्यते। शब्दार्थौ यदि काव्यं स्यात् तर्हि इदानीं मया किञ्चित् शब्दः उच्चार्यते, तस्य अर्थः अपि वर्तते, तर्हि मया इदानीं काव्यं रच्यते इति उच्यते वा, वक्तुं शक्यते वा? शब्दार्थौ खलु काव्यं। तर्हि सर्वाणि शास्त्राणि काव्यानि भवन्ति, तत्रापि शब्दः वर्तते, अर्थोऽपि भवति। तर्हि अयुन् अथवा इतो एनचि इत्यपि एकं काव्यं स्यात्। परन्तु तथा अस्माभिः न स्वीक्रियते। तत्र कारणं किम्? तत्र कारणं तर्हि शब्दार्थौ इति विशेष्यस्य विशेषणानि कानिचित् दीयन्ते। अदोषौ सगुणौ सालङ्कारौ शब्दार्थौ। तर्हि दोषरहितौ एवं गुणालङ्कारसहितौ यौ शब्दार्थौ तौ काव्यम् इति उच्यते। तर्हि तयोः मिलित्वा काव्यत्वं भवति। इदं सर्वम् अग्रे अस्माभिः पठ्यते। तर्हि केवलं शब्दे काव्यत्वमस्ति वा, केवलम् अर्थे काव्यत्वमस्ति वा, अथवा उभयोः मिलित्वा काव्यत्वमस्ति वा इत्यादि विचारः अग्रिमग्रन्थेषु क्रियते एव। सामान्यतया सर्वैः इदानीं पूर्वम् अस्माभिः यत् पठितमस्ति
प्रतापरुद्रीयम् इत्यादि तत्सर्वत्रापि शब्दार्थो काव्यं केवल शब्दार्थयोः काव्यत्वं नास्ति अपि तु गुणालङ्कारसहितयोः दोषरहितयोः शब्दार्थयोः काव्यत्वं वर्तते इति ज्ञातम्। इदानीं दोषरहितौ अदोषौ इति उक्तं खलु, अदोषौ सगुणौ सालङ्कारो। तर्हि दोषाः के इति ज्ञातव्यं भवति। लक्षणं तु उक्तं शब्दार्थो नाम दोषरहितौ गुणालङ्कारसहितौ शब्दार्थो काव्यम्। इदानीं काव्यस्य खलु प्रकाशः क्रियते, तर्हि काव्यं किं भवति? शब्दार्थो काव्यं भवति। कीदृशशब्दार्थो इति अग्रे विशेषणानि। तर्हि प्रथमतया अस्माभिः किं ज्ञातव्यं? शब्दः नाम कः, अर्थः नाम कः, तत् ज्ञातव्यं खलु। शब्दः नाम कः भवति, अर्थो नाम कः। शब्दे भेदाः भवन्ति वा, अर्थे भेदाः भवन्ति वा, नानाविधशब्दाः भवन्ति। यद्यपि अस्माभिः केवलं शब्दः अर्थः इति सामान्यरूपेण उच्यन्ते, परन्तु वस्तुगत्या शास्त्रदृष्ट्या नैके अर्थाः नैके शब्दाः भवन्ति। तेषां नामानि अग्रे उच्यन्ते। वाचकशब्दः, लाक्षणिकशब्दः, व्यञ्जकशब्दः। तर्हि शब्दे त्रैविध्यम् अस्ति, एवम् अर्थेपि त्रैविध्यं, चातुर्विध्यम् एवम् एते अनेके भेदाः। तर्हि इदानीं पश्यन्तु, शब्दार्थौ काव्यम् इति उक्तं। तर्हि शब्दार्थौ इत्यत्र शब्दः कः, अर्थः कः इति प्रथमम् अस्माभिः ज्ञातव्यम्। तद् ज्ञातं चेत् तत्र किञ्चित् विशेषणं दत्तम्, अदोषौ सगुणौ सालङ्कारौ। तर्हि दोषाः के इति ज्ञातव्याः। सामान्यतया भाषायां विद्यमानाः दोषाः यदि उच्यन्ते तर्हि तत्तु सर्वशास्त्रसम्मतं भवति। व्याकरणरीत्या दुष्टं पदं केनापि प्रयुक्तं न शक्यते। यदि प्रयुज्यते चेत् दोषः इति सर्वैः ज्ञायते। तर्हि अदोषौ इत्यत्र दोषपदेन तद् वक्तव्यम् इति न। व्याकरणरीत्या कश्चन दोषः काव्येन कर्तव्यः इति तदर्थम् अदोषशब्दः न प्रयुक्तः स्यात्। यतः तत् सर्वशास्त्रसम्मतं भवति। व्याकरणे किं वेदान्ते वा भवतु, न्याये वा भवतु, भाषायाः विरोधेन किञ्चित् प्रयोगः कर्तुं न शक्यते, क्रियते चेत् दोषः एव। तर्हि अत्र दोषः, काव्ये दोषः इत्यस्य अन्यः कश्चन अर्थः भवेत्। तर्हि ते दोषाः के भवन्ति इति ज्ञातव्यम्। अनन्तरं सगुणौ, तर्हि गुणाः के? सगुणौ इत्युक्तं गुणशब्दस्य प्रत्येकस्मिन् शास्त्रे भिन्नभिन्नपदार्थः भवति। वेदान्ते कः गुणशब्देन किं स्वीक्रियते? सत्त्वगुणः एवं तत्र अर्थः स्वीक्रियते। व्याकरणे अदेङ्गुणः इति उच्यते। न्यायशास्त्रे चतुर्विंशतिर्गुणाः, रूपरसगन्धादि चतुर्विंशतिर्गुणाः स्वीक्रियन्ते। एवं भिन्नभिन्नशास्त्रे भिन्नभिन्नगुणाः भवन्ति। सामान्यशास्त्रे सामान्यव्यवहारे गुणाः इत्यस्य कः अर्थः? स्वभावः अथवा तदेव शान्तत्वं, सत्यत्वम्, एते गुणाः उच्यन्ते। तर्हि सः अतीव क्षमावान्, पराक्रमशाली, धीरः, शूरः, एते गुणाः इति। परन्तु अस्मिन् शास्त्रे काव्यशास्त्रे तावत् एते गुणाः न स्वीक्रियन्ते। एते गुणाः भवन्तु नाम तेषां रीत्या मर्यादया ते गुणाः भवितुमर्हन्ति, परन्तु अलङ्कारशास्त्रे गुणाः पृथक् गण्यन्ते। ते गुणाः के भवन्ति? ओजःप्रसादादयः, तत्र भेदाः भवन्ति, परभेदः वर्तते। तर्हि तत्र विचारः कर्तव्यः। तर्हि तेषां ज्ञानं तु अपेक्षते। गुणाः नाम के, तेषां स्वरूपं किं, तेषां भेदः कः, एतत् सर्वं ज्ञातव्यम्। अनन्तरं किमस्ति? सालङ्कारो, अलङ्कारः वर्तते। अलङ्कारः कः? तत्र द्वैविध्यम् उच्यते। तर्हि शब्दालङ्कारः, अर्थालङ्कारः इति। शब्दालङ्कारे अनेके भेदाः, अर्थालङ्कारे अनेके भेदाः। एतत् सर्वं यदा ज्ञायते तदानीमेव अस्य वाक्यस्य ज्ञानं भवति। अदोषौ सगुणौ सालङ्कारो शब्दार्थो काव्यम्। तर्हि काव्यस्य प्रकाशः अनेन ग्रन्थेन क्रियते। अत्र वस्तुगत्या
प्रथमप्रकाशः नाम तत्र उल्लासः इति उच्यते। प्रथम उल्लासे केवलं काव्यस्य अनुबन्धचतुष्टयम् इति उच्यते खलु। अधिकारिकः, प्रयोजनं किं, विषयः कः, सम्बन्धः कः इति चतुष्टयं वक्तव्यम् इति। तर्हि इदं सर्वम् अत्र उच्यते। अस्मिन् ग्रन्थे कः विषयः, कस्य प्रतिपादनं क्रियते, अस्य ग्रन्थस्य पठनेन किं ज्ञानं नाम कीदृशं ज्ञानं प्राप्यते इति विषयः प्रतिपाद्यते। अनन्तरम् अधिकारी अपि ज्ञायते, अनन्तरं प्रयोजनं किम् इति उच्यते, अनन्तरं काव्यस्य कारणं किम् इति उच्यते, अग्रे काव्यस्य भेदः नाम काव्यस्वरूपम् उच्यते। काव्यस्वरूपकथनानन्तरं काव्यभेदः, तत्र उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यं, तावता प्रथम उल्लासः समाप्तः। द्वितीये तृतीये च किं क्रियते, शब्दः अर्थः इत्युक्ते शब्दार्थोपरिकाव्यं। तर्हि शब्दः कः, शब्दस्य लक्षणं किं, शब्दः कीदृशः इति आरभ्यते। एवम् अर्थस्यापि भेदः उच्यते। तदुक्त्वा तन्मध्ये शब्दार्थयोः या वृत्तिः भवति, व्यापारः, अभिधा, लक्षणा इत्यादि, तेषामपि परिचयः कर्तव्यः एव भवति इति कृत्वा तेषां ज्ञानम् अपि तत्र तेषां विषये परिचयः अपि क्रियते, तज्ज्ञानमपि बोध्यते। अनन्तरं चतुर्थे पञ्चमे तत्रैव विद्यमान व्यञ्जना, लक्षणा इत्यादीनां रसस्य च भेदः उच्यते। षष्ठे तावत् गुणाः उच्यन्ते, सप्तमे दोषाः भवन्ति। अहं मन्ये षष्ठे तावत् गुणीभूतव्यङ्ग्यम् इति तस्य भेदः उच्यते। एवम् अनन्तरं सप्तमे दोषाः उच्यन्ते, अष्टमे गुणाः उच्यन्ते, नवम उल्लासे शब्दालङ्काराः, दशम उल्लासे अर्थालङ्काराः। तावदेव। यथा सप्तपदार्थाः इति उक्त्वा ते सप्तपदार्थाः के इति अग्रे तत्र द्रव्याणि आरभ्य सम्पूर्णग्रन्थः, तद्वदेव अत्रापि शब्द अदोषो सुगुणो सालङ्कारो शब्दार्थो काव्यम् इत्यस्य विवरणं क्रियते अनेन ग्रन्थेन। तर्हि अस्य ग्रन्थस्य पठनेन किं ज्ञायते, अस्य वाक्यस्य ज्ञानं भवति। अवगतं वा? अतः सम्पूर्णग्रन्थः विषयः महान् इति न, अस्माभिः ज्ञातव्यः विषयः, ज्ञातः विषयः अयमेव स्यात्। अस्य ग्रन्थस्य पठनेन किं ज्ञानम् अस्माभिः प्राप्तं चेत् अस्य वाक्यस्य अर्थः सम्यक् ज्ञायेत। सगुणौ सालङ्कारो दोषरहितो शब्दार्थो काव्यम् इति यः सिद्धान्तः अस्ति, तस्य सम्यक् ज्ञानम् अस्माभिः प्राप्तं स्यात् भवतु। परन्तु अत्र अस्मिन् ग्रन्थे अनेन आचार्य मम्मटेन किञ्चित् नाम काव्यलक्षणकथनसमये ईषत् परिवर्तनं कृतमस्ति। अस्माभिः प्राचीनकाले नाम प्राचीन आचार्याणां ग्रन्थात् इदमेव ज्ञातम् आसीत्, दोषरहितौ गुणालङ्कारसहितौ शब्दार्थौ काव्यम्। परन्तु अत्र आचार्यैः, मम्मटाचार्यैः उच्यते क्वचित् अलङ्काररहितौ अपि शब्दार्थौ काव्यं भवतः। तददोषौ शब्दार्थौ सगुणौ अनलङ्कृती पुनः क्वापि पुनः अनलङ्कृती नाम अलङ्काररहितौ अपि शब्दार्थौ इति एतेषाम् ईषत् परिवर्तनं वर्तते, दृश्यते। तत्र किं कारणम् इत्यादिकं तैः एव अग्रे उच्यते। भवतु नाम। तथा च सम्पूर्णग्रन्थस्य विषयः अयमेव। अतः एव अत्र नाट्यादिविषयाः न आनीताः। एवं यद्यपि काव्यभेदे दृश्यकाव्यम् इत्यस्मिन् भेदे ते सर्वेपि आगच्छन्ति, नाट्यभेदाः सर्वेपि, परन्तु तत्र एतेषां प्रवृत्तिः यतः तत् पृथक् भवति। दृश्यकाव्यस्य विषये अनेके विषयाः वक्तव्याः भवन्ति इति कृत्वा अत्र उक्तम्। एवं वृत्तविषये यद्यपि श्लोकाः प्रायशः पद्यकाव्यम् इति, श्रव्यकाव्ये अस्माभिः काव्यत्रयं पूर्वं पठितं स्यात्। पद्यकाव्यं, गद्यकाव्यं, चम्पूकाव्यम् इति खलु। गद्यपद्योभयमयं चम्पूरित्यभिधीयते। तर्हि गद्यपद्य उभयात्मकं चम्पूः इति काव्यत्रयं श्रव्यकाव्ये अस्माभिः पठितं। तत्र यद्यपि पद्यकाव्यविषये पद्यानां निर्माणार्थं छन्दसः ज्ञानं, वृत्तानां ज्ञानं तु अपेक्षते। तदर्थम् अनेके ग्रन्थाः भवन्ति। तत्र विचारः अपि न क्रियते,
कर्तुमपि न शक्यते। तत्र अस्माभिः ज्ञातव्यं भवति तावदेव। ओ अत्र वसन्तलका इत्यस्य लक्षणं किं, शार्दूलक्रीडनमिति वृत्तस्य लक्षणं किम् इति केवलं ज्ञातव्यं, विचारस्य विषयो नास्ति। परन्तु अत्र तावत् अनेके विषयाः विचार्यन्ते। तथा च अत्र यल्लक्षणं दत्तं काव्यस्य तस्य लक्षणस्य विवरणं विशदीकरणं क्रियते। सगुणौ क्वचित् अलङ्काररहितौ अदोषौ शब्दार्थौ काव्यम् इति काव्यस्य लक्षणं दत्तं, तस्य लक्षणस्य प्रकाशनं क्रियते, विवरणं क्रियते। अतः तस्य ज्ञानमेव इदानीम्। अतः काव्यस्य प्रकाशः इत्युक्ते किं रघुवंशस्य अथवा किरातार्जुनीयस्य काव्यस्य प्रकाशः प्रभवति इति न। काव्यं कर्तुं ये इच्छन्ति, अतः एव तत्र काव्यकारणकथनसमये एतानि कारणानि भवन्ति इति तत्र कारणत्रयं मिलित्वा हेतुः इति एते वदन्ति। शक्तिः, निपुणताभ्यासः, काव्यशास्त्राध्यवेक्षणात्, काव्यज्ञशिक्षयाभ्यासः इति हेतुः चतुर्भवे इति अग्रे काव्यकरणे। तर्हि एतेषाम् इदानीं दृष्टिः कुत्र अस्ति? काव्यपठनेन। काव्यं पठितुम् इदं सर्वं ज्ञातव्यम् इति न, परन्तु यदि ज्ञात्वा पठ्यते तर्हि रसास्वादः भवेत्। सङ्गीतस्य विषये किञ्चित् ज्ञानं सम्पाद्य रागः नाम कः, आनन्दभैरवी इत्यस्य रागस्य स्वरूपं किम् इति ज्ञात्वा यदि कच्चेरि गच्छति, तर्हि यदि कश्चन गायति सम्यक्, सः तु तस्य रागस्य आस्वादं कर्तुं प्रभवति। अस्माभिः किं क्रियते? केवलं हा हा सवाष् एवम् उक्त्वा आगम्यते। परन्तु यः ज्ञात्वा गच्छति तस्य कृते तावत् परमानन्दः भवति खलु। तद्वत् यद्यपि अस्माभिः प्राक्शिरोम्य मध्ये वा अथवा BA मध्ये वा सर्वत्रापि शाकुन्तलं पठितमस्ति, संस्कृतं पठितमस्ति, किरातार्जुनीयं, शिशुपालवधं सर्वाणि प्रायशः काव्यानि पठितानि वर्तन्ते, नाटकरूपाणि वा भवन्तु अथवा गद्यरूपाणि वा, परन्तु आस्वादः प्राप्तो वा, कुतः आस्वादः न प्राप्तः, तत्र के विषयाः आस्वादनीयाः इति अस्माभिः न ज्ञातं। तत्र काव्ये कः अलङ्कारः अस्ति, तत्र कः गुणः वर्तते, एते विषयाः न ज्ञाताः। केवलं श्लोकः पठ्यते, अर्थः ज्ञातः, किञ्चित् परीक्षा लिखिता, तर्हि काव्यपठनं तु कर्तुं शक्यते। एतद् ज्ञानं विनापि काव्यपठनं भवितुमर्हति। परन्तु काव्यकरणार्थं, काव्यरचना येन क्रियते, रचनार्थम् इदं ज्ञानं तु अपेक्षते। अतः काव्यकारणानि इत्यस्य काव्यं ये कर्तुम् इच्छन्ति तेषां कृते इदं सर्वम् अपेक्षते, एतत्त्रयम् अपेक्षते इति काव्यकारणम् उच्यते अग्रे। अस्तु नाम, तथा च अस्य ग्रन्थस्य, अस्माभिः यः ग्रन्थः इदानीं पठितुं स्वीकृतः वर्तते, अस्य ग्रन्थस्य स्वरूपम् इदमेव अस्ति। काव्यस्य लक्षणं, तस्य विवरणं। प्रायशः अयमेव मार्गः सर्वैः आदृतः, प्रायशः सर्वत्रापि। प्रतापरुद्रीयेपि तथैव गच्छति। किञ्चित् ईषद् तैः नायकस्य विषये नायकप्रकरणम् इति किञ्चित् योजितमस्ति। अतः एव पुनः अग्रे नाटकप्रकरणमपि तैः योजितमस्ति। अतः ते तु नाटकस्य विषये किञ्चित् परिचयं कर्तुं कारयितुम् इच्छां प्रकटितवन्तः। अतः आरम्भे नायकस्य विषये वैशिष्ट्यं वक्तव्यं, नायकः के, नायकः कः, नायिकाः काः भवन्ति इत्यादि तत्र पर्यालोचितवान् प्रतापरुद्रीये। परन्तु प्रायशः अन्येषु सर्वेषु ग्रन्थेषु एवमेव स्यात्। सामान्यतया सर्वेपि यत्र विषयाः विचारिताः भवन्ति, तत्र काव्यस्य स्वरूपं यद्भवति तत्र एकैकशः, नाम जलप्रयोगम् उच्यते खलु, तर्हि अत्रापि सगुणो इत्युक्ते गुणाः के, सालङ्कारः इत्युक्ते अलङ्काराः के, एवं अदोषो इत्युक्ते दोषाः के, शब्दार्थो इत्युक्ते शब्दः कः, अर्थः कः, एवं क्रमेण तत्र विचारः क्रियते इति भवतु नाम। परन्तु एतत् अतिरिच्य क्वचित् एकस्मिन्नेव विषये अधिकः किम् अधिका श्रद्धा प्रदर्शिता स्यात्, अधिकः प्रयत्नः कृतः स्यात्। यथा ध्वन्यालोकः इति कश्चन ग्रन्थः अस्ति, तर्हि ध्वनिविषये एव विचारः क्रियते। इतरेषु विषयेषु अत्र यथा भवति गुणः नाम कः, तत्र तथा तावान् विचारः न क्रियते। एकेन पदेन वा एकस्यां कारिकायां वा उच्यते, तावदेव
शब्दकाव्यं वा शब्दार्थकाव्यं वा इत्यत्र महान् किम् आग्रहः तथा तत्र वादविवादादिकं तु न क्रियते। स्वाभिप्रायं तु प्रकटयन्ति, परन्तु तेषां तत्र फोकस् कुत्र वर्तते? ध्वनिविषये एव। तथा केचन ग्रन्थाः भवन्ति, एकं विषयं स्वीकृत्य सम्पूर्णग्रन्थः रच्यते, तदपि भवति। भवतु नाम इदानीं काव्यप्रकाशे ममडाचार्यः एवम् आरम्भं करोति। ग्रन्थारम्भे विघ्नविघाताय समुचितैष्टदेवतां ग्रन्थकृत्परामृशति। ग्रन्थस्य आरम्भे विघ्नविघाताय एवम् अस्माभिः युष्माभिः पठितं स्यात् मुक्तावली इत्यादिषु। मङ्गलं समाप्तिकारणं। मङ्गलं कुतः क्रियते? समाप्त्यर्थं। ग्रन्थस्य समाप्तिः स्यात्, अतः मङ्गलं क्रियते। ग्रन्थस्य समाप्तिः कुतः कदा न स्यात्? यदि मध्ये विघ्नः यदि स्यात् तर्हि समाप्तिः न भवेत्। तथा च विघ्नविघाताय मङ्गलं क्रियते। यदि विघ्नः नश्यति तदानीं सः ग्रन्थः समाप्तिं योष्यति। तदर्थं विघ्नविघाताय अत्र ग्रन्थस्य आरम्भे अयमपि मम्मटाचार्यः समुचित इष्टदेवतां परामृशति इति उच्यते चेत् सम्यक् भवेत्। परन्तु समुचित इष्टदेवताम्, अत्र यद्यपि इष्टदेवता भवतु नाम, परन्तु समुचित इष्टदेवता स्यात् प्रायशः कवेः सरस्वती इष्टदेवता भवितुमर्हति। परन्तु अत्र कविना अग्रे किम् उच्यते? केवलं सरस्वत्याः नमस्कारः न क्रियते, अपि तु कवेः या सरस्वती वर्तते, कविवाग् या वर्तते, तर्हि कवेः वाक् या वर्तते सा जयति इति वदति। तथा च वाग्रूपा या सरस्वती ताम् अत्र परांशति। अतः समुचित इष्टदेवताम्। यतः काव्यप्रकाशः खलु ग्रन्थः, तर्हि काव्यं केन क्रियते? कविना क्रियते। यः काव्यं करोति सः कविः भवति। तर्हि कवेः वाग्रूपा या वर्तते सरस्वती, तस्याः स्तोत्रेण अथवा तस्याः नमने तावत् औचित्यं स्यात् इति कृत्वा समुचित इष्टदेवतां ग्रन्थकृत् परामृशति। अत्र पुस्तकस्य क्वचित् कारिकाकारः एकः स्यात्, वृत्तिकारः एकः स्यात्, क्वचित् उभावपि एक एव। नाम उभौ इत्युक्ते कारिका एवं वृत्तिः इति उभयमपि एकेनैव कृतं स्यात्। युष्माभिः वामनालङ्कारे पठितं स्यात्। वामनालङ्कारे सूत्रमपि तेनैव रचितं, वृत्तिरपि तेनैव लिखिता आसीत्। तद्वत् अत्रापि काव्यप्रकाशकारैः एव, नाम मम्मटाचार्यैः एव कारिकापि लिख्यते, वृत्तिरपि लिख्यते। तत्र मङ्गलपद्यं वर्तते। नीतिकृतनियमरहितां राधैकमयीम् अनन्यपरतन्त्राम् अवरसरुचिरां निर्मितिम् आददति भारती कवेर्जयति। नियतिकृतनियमरहिताम्। श्लोके कवेः भारती जयति। सर्वत्रापि वक्तुः विवक्षा कुत्र अस्ति इति विषयः कः, अस्य श्लोकस्य विषयः कः इति ज्ञातव्यम्। तर्हि श्लोके किं वक्तुमिच्छति? कवेः भारती जयति, तदेव वक्तव्यः विषयः। सा भारती कीदृशी वर्तते इति ज्ञातुं विशेषं ददाति। निर्मितिम् आदधति। केवलम् एकमेव विशेषणं, भारत्याः विशेषणमस्ति एकमेव, आदधति। किम् आदधति? आदधति नाम दधाना इत्यर्थः। किं दधाना अस्ति भारती? कवेः भारती निर्मितिम् आदधति। निर्मितिः नाम निर्माणं, सृष्टिः। तर्हि काञ्चित् सृष्टिम् आदधति, दधाना या कवि भारती वर्तते सा जयति इति श्लोकस्य अर्थः। इदानीं निर्मितेः कानिचित् विशेषाणि दीयन्ते। नियतिकृतनियमरहितां प्रादैकमयीम् अनन्यपरतन्त्रां नवरसरुचिराम् इति चत्वारि विशेषणानि निर्मितेः भवन्ति। तर्हि तादृशीं निर्मितिम् आददति या कवेः भारती भवति सा जयति। अस्तु, इदानीं नीतिकृतनियमरहितां प्रादैकमयीम् अनन्यपरतन्त्रां नवरसरुचिराम् इति एतत् सर्वं कस्याः निर्मितेः विशेषणं?
कविभारत्याः विषये अत्र उच्यते। तर्हि कविभारती तावत् एतादृश निर्मितिधारिणी वर्तते। कविभारती एतादृशनिर्माणधारिणी, तर्हि एतां निर्मितिम् आदधति, दधाना वर्तते कविभारती। तर्हि अत्र सामान्यतया अर्थः उच्यते नियतिकृतनियमरहिता। नियतिः नाम प्रकृतिः। प्रकृत्या यः नियमः क्रियते सः नियतिकृतनियमः, तादृशनियमैः रहिता भवति। तर्हि प्रकृत्या यः नियमः भवति सः नियमः कविभारत्याः न भवति। अनन्तरं क्लादैकमयीं, केवलम् आह्लादमयीं सन्तोषमयीं, अनन्यपरतन्त्राम्, अन्यपरतन्त्रा नास्ति। अन्यपरतन्त्रा वस्तुगत्या अन्य पर इति पदद्वयमपि समानमेव भवति खलु। अन्यपदस्य परपदस्य एकैव अर्थः, परन्तु अत्र परतन्त्रा इत्यस्य अधीनत्वम् इति अर्थः स्वीक्रियते। परतन्त्रा नाम अधीना, अन्यपरतन्त्रा इत्यस्य अन्यदधीना, अनन्यस्य अन्य अधीना नास्ति। अन्य अधीना नास्ति इत्यस्य अर्थः स्वाधीना। तथा च अनन्यपरतन्त्राम्, अनन्यपरतन्त्रा भवति, अन्यदधीना न भवति कवेः भारती। अनन्तरं नवरसरुचिराम्, नवरसैः अपि, शृङ्गारादि नवरसैः अपि रुचिरा वर्तते, शोभना वर्तते, तादृशीं निर्मितिम्, एतत् सर्वं निर्माणस्य निर्मित्याः विशेषणं, तादृशीं निर्मितिं सृजनस्य सृष्टेः निर्मितिं सृष्टिम् आदधति, दधाना धार्यमाणा या कवेः भारती सा जयति। श्लोके कवि भारतीं, कवेः वाग्रूपां सरस्वतीं नमति, जयति इत्यस्य नमनमिति तैः एव अर्थः अग्रे उच्यते भवतु। इदानीं वृत्ततैः किञ्चित् अग्रे अन्यादशरूपया लिख्यते। यतः निर्मितिम् आददति इति उक्तं, कारिकायां निर्मितिम् आददति, निर्माणं दधाना, निर्मितिः नाम सृष्टिः। सृष्टिः इति शब्देनैव, सृष्टिः तावत् लोके ब्रह्मणः विषये एव प्रसिद्धा वर्तते। नाम ब्रह्मा तावत् सृष्टिकर्ता इति लोके प्रसिद्धिः। तस्मात् इदानीं ब्रह्मणः या सृष्टिः वर्तते तस्याः विषये वृत्तौ लिख्यते। श्लोके तावत् कवेः भारती विषये, कविभारती विषये या सृष्टिः तस्याः सृष्टेः विषये नियतिकृतनियमरहितां क्लादैकमयीम् इत्यादि उक्तं खलु। इदानीं लोके सृष्टिकर्ता इति यः प्रसिद्धः ब्रह्मा, तस्य सृष्टिविषये किं किं भवति, ब्रह्मणः सृष्टौ किं स्यात् इति इदानीम् अत्र लिख्यते। नियतिशक्त्या नियतरूपा, ब्रह्मणः सृष्टिः निर्मितिः या वर्तते सा ब्रह्मणः सृष्टिः कीदृशी भवति, नियतिशक्त्या नियतरूपा, प्रकृतिशक्त्या नियतरूपा स्यात्, नियन्त्रिता स्यात्, सुखदुःखमोहस्वभावा। सुखदुःखमोह इति गुणत्रयेनापि, नाम सत्त्वरज रजः तमः इति गुणत्रयं भवति इति उच्यते। गुणत्रयात्मिका माया। तर्हि प्रपञ्चे इदं सर्वं माया, किं मायायाः विकारः भवति, इदं सर्वं विकारं भवति इति कृत्वा प्रपञ्चः नाम सर्वं जगत् त्रिगुणात्मकं भवति, गुणत्रये कुत्रापि अन्तर्भवति, तथा च गुणत्रयात्मकं सर्वं जगत्। तर्हि तत्र गुणत्रयस्यापि यत् कार्यं वर्तते, सत्त्वस्य सुखं, रजसः दुःखं, तमसः मोहः, एतत्त्रयमपि अवश्यं स्यात् ब्रह्मणः सृष्टौ। तर्हि ब्रह्मसृष्टिः तावत् सुखदुःखमोहस्वभावा वर्तते। किञ्च तत्र किम् उक्तमासीत्, अनन्यपरतन्त्राम् इति खलु उक्तम्। अत्र उच्यते परमान्वाद्युपादानकर्मादिसहकारिकारण
परतंत्रा परमान्वादी उपादान कर्मादि सहकारी कारण परमान्वादी उपादान कर्मादि सहकारी कारण पश्यतु परमान्वादी उपादानम् अपेक्षते उपादान कारणं निमित्त कारणं एवं कारणानि भवन्ति उपादान कारणं नाम इदानीम् अस्य पुस्तकस्य कृते पेपर् उपादान कारणं भवति अस्य टेबल् वर्तते अस्य उपादान कारणं भवति कश्चन वृक्षः वृक्षस्य शाखां खलु खण्डशः कृत्वा किमपि एवं कुर्वन्ति तर्हि सर्वस्यापि इदानीं घटस्य मृण्मयघटस्य उपादानकारणं मृत् सुवर्ण अङ्गुलीयकस्य उपादानकारणम् अस्य अङ्गुलीयकस्य उपादानकारणं किम् अवगम्यते वा मृण्मयघटस्य उपादानकारणं मृत् तर्हि सुवर्ण अङ्गुलीयकस्य उपादानकारणं किं भवति सुवर्णं खलु उपादानकारणं सुवर्णं विना सुवर्ण अङ्गुलीयकम् आगच्छति वा तदेव कारणं सर्वस्यापि जगत्कारणं तथा मास्तु शाकुन्तले सप्तमाङ्के प्रश्नः परीक्षा भवति तर्हि तत्र एकं वाक्यं दत्त्वा इदं वाक्यं केन उच्यते कुत्र उच्यते सन्दर्भं लिखत इति प्रश्नः सः लिखति छात्रः किम् अभिज्ञानशाकुन्तले कालिदासः वदति इदं किम् असत्यं वा अभिज्ञानशाकुन्तलं कालिदासेन कृतं तर्हि तत्र यानि वाक्यानि सन्ति तानि वाक्यानि कालिदासेन उच्यमानानि भवन्ति तर्हि सप्तमाङ्को वा भवतु अष्टमाङ्को वा षष्ठाङ्को वा भवतु अभिज्ञानशाकुन्तले खलु सः लिखति चेत् शाकुन्तले अभिज्ञानशाकुन्तले कालिदासः वदति तर्हि अस्य छात्रस्य कृते परीक्षा कुत्रापि न भवति प्रथमाङ्कपरीक्षा वा भवतु षष्ठाङ्कपरीक्षा वा भवतु यत्र कुत्र वा प्रश्नः क्रियताम् उत्तरं किं भवति अभिज्ञानशाकुन्तले कालिदासः वदति एवम् उच्यते चेत् किं कर्तुं शक्नोति अध्यापकः तत्र राङ्ग् इति वक्तुं शक्नोति वा अथवा करेक्ट् इति वदति वा अस्मिन् अङ्के दुष्यन्तेन दमयन्तं दृष्ट्वा उच्यते अथवा किं सर्वदमनं दृष्ट्वा उच्यते अथवा शकुन्तलां दृष्ट्वा शकुन्तलाम् इति उच्यते इति एवं उच्यते चेत् इदं साधु अथवा इदम् असाधु इति वक्तुं शक्नोति प्रश्नस्य उत्तरं लिख्यते कालिदासेन अभिज्ञानशाकुन्तले उक्तम् अतः मया प्रश्नः कृतः अस्य कृते किम् उपादानकारणं तत् जगदेव उपादानकारणम् अङ्गुलीयकस्य कृते तदेव जगदेव कारणम् इदानीं ट्यूब्लैट् कृते उपादानकारणं किं जगदेव कारणं सर्वं जगति अस्ति एवम् उच्यते चेत् अहं किं करिष्यामि भोः भवतु तर्हि अङ्गुलीयकस्य सुवर्णाङ्गुलीयकस्य सुवर्णमेव कारणं पश्यतु उपादानकारणं तावत् उपादेयम् अस्मिन् वस्तुनि कार्येपि भवति भोः कार्ये तद् भविष्यति सर्वं भवद्भिः तत्त्वसङ्ग्रहे पठितं स्यात् पठितव्यम् आसीत् परन्तु भवद्भिः न पठितम् अतः अयं क्लेशः कार्येण कारणेन सह इत्यादि उच्यते खलु तर्हि कार्यं कारणेन मिलित्वैव भवति नाम यत् कारणं कार्येन मिलित्वा भवति तत् उपादानकारणम् इदानीं सुवर्णं कारणम् इति उच्यते परन्तु सुवर्णम् इदानीम् अस्ति वा न वा अङ्गुलीयके अस्ति कार्ये अङ्गुलीयके सुवर्णम् अस्ति वा न वा अस्ति एव तर्हि एतत् कारणं यदि न स्यात् तर्हि कार्यमपि न स्यात् यदि अस्मान् अङ्गुलीयकात् सुवर्णं निष्कासयामि तर्हि अङ्गुलीयकं भवति वा अस्मात् पटात् सर्वान् तन्तून् निष्कासयामि तर्हि पटः भवति वा परन्तु तन्तोः नाम तन्तवः अत्र पटस्य कारणानि इति उच्यन्ते तर्हि पटुः उपादानकारणं तन्तुः उपादानकारणं पटस्य कृते उपादानकारणं भवति एवमेकं नाम उपादानकारणं नाम
तत् स्वीकृत्य कर्तुं शक्नोति। कुलालः मृदं स्वीकृत्य एव घटं कर्तुं शक्नोति। तर्हि मृत् उपादानकारणं। निमित्तकारणं किं? चक्रादिकम् अपेक्षते। एकं मृदस्य तावता घटः कर्तुं न शक्यते। तर्हि तस्य घटः स्वरूपम् आनेतुं तत्र चक्रादिकं दण्डादिकं सर्वम् अपेक्षते खलु। इदं सर्वं निमित्तकारणम्। एवं कारणानि उच्यन्ते खलु। सहकारिकारणं कुलालः इत्यादयः अथवा तस्य मृदः आनय तस्याः मृदः आनयनार्थं शकटादिकम् उपयुज्यते खलु। तद्वत् कारणानि भवन्ति। तादृशकारणानि ब्रह्मणः सृष्टौ अपेक्षितानि भवन्ति। ब्रह्मा यदि जगतः सृष्टिं करोति तर्हि तस्य कृते किम् अपेक्षते? परमाणुवादिः अपेक्षते। यदि परमाणुः नास्ति तर्हि पृथिवी परमाणुः यदि न भवति तर्हि पृथिवी न जायते। नाम पृथिवीं कर्तुं ब्रह्मा न पारयति, न शक्नोति। यदि पृथिवी न भवति तर्हि पार्थिववस्तूनि भवन्ति वा? वृक्षः जायते वा, लताः जायन्ते वा, पर्वतः भवति वा? तर्हि पार्थिवानि कानि अपि न भवन्ति। तर्हि पृथिव्याः कृते पृथिवीपरमाणुः अपेक्षते। पृथिवीपरमाणुः उपादानकारणं वर्तते। तर्हि पृथिवीपरमाणुः स्वीकृत्यैव ब्रह्मा सृष्टिं कर्तुं भवति। तर्हि ब्रह्मणः सृष्टौ परमाण्वादी उपादानकारणम् अपेक्षते। एवमेव कर्मादि सहकारिकारण कर्मादिसहकारिकारण कर्म किञ्चित् अपेक्षते खलु। तन्नास्ति चेत् एवं परमाणु अस्तु मृद् अस्ति भोः, कुलालः अपि अस्ति, तण्डुलं वर्तते, माता अपि अस्ति गृहे, पाकः जायते वा? ब्रह्ममध्ये तण्डुलानि सन्ति, तण्डुलाः वर्तन्ते। इयमपि माता अपि अत्र स्नानं कृत्वा पाकशालां प्रति आगता। सापि तिष्ठन्ती वर्तते, पश्यन्ती वर्तते। तण्डुलं किं स्वयं पक्वं भवति वा? कर्तव्यं भवति। जले संस्थाप्य किमपि कृत्वा तस्य शोधनं कृत्वा शुद्धीकृत्य पुनः अग्नौ पात्रं संस्थाप्य तस्य क्वथनसमये नाम जलस्य उष्णीकरणे एतत् सर्वं कर्म अपेक्षते खलु। एतन्नास्ति चेत् स्वयं यद्यपि उपादानकारणम् अस्ति, इयमपि वर्तते, माता अपि अस्ति अथवा पाचकः अस्ति, तर्हि कार्यं भवति वा? कार्यम् अपेक्षते, कर्मादि अपेक्षते। तर्हि ब्रह्मा यद्यपि स्यात्, परमाणुः स्यात्, परन्तु ब्रह्मणा किं कर्तव्यं? परमाणुवादि स्वीकृत्य सृष्ट्यादिकं कर्तव्यं भवति। तथा च तादृश तर्हि तदानीं सृष्टिः भवति, नो चेत् सृष्टिः न भवति। परमाणुः परमाणुरूपेणैव स्यात्, ब्रह्मा ब्रह्मैव स्यात्। ब्रह्मा कदा सृजति इति उच्यते अस्माभिः, यदा सः परमाणुवादिकं स्वीकृत्य किञ्चित् करोति तदानीमेव सृष्टिः। यदि तन्न भवति तर्हि प्रलयकालः, प्रलयानन्तरं किमपि न भवति। पुनः यदा ब्रह्मा आगच्छति सः किं करोति? तपः इत्यादिकं करोति प्रथमम्, अनन्तरं सृष्टिकर्तुम् आरभते। तदानीं सः परमाणुवादिकं स्वीकृत्य कर्म करोति, तदानीं सृष्टिः भवति इति उच्यते। तथा च एतादृश परमाण्वादि उपादानकारणस्य कर्मादिसहकारिकारणस्य च परतन्त्रा वर्तते ब्रह्मणः सृष्टिः। ब्रह्मणः सृष्टिः एवमेव भवितुम् अर्हति। किञ्च षड्रसा, सा भवति षड्रसा। षड्रसा नाम अत्र किं मूलकारिकायां किम् उक्तमासीत्? नवरसरुचिराम् इति उक्तमासीत्। अत्र तु षड्रसोपेता भवति ब्रह्मणः सृष्टिः। नाम ब्रह्मसृष्टिः नाम जगत्सृष्टिः, लोकसृष्टिः। अत्र लोके जगति षड्रसाः भवन्ति। मधुर अम्ल लवण कटुकषाय रिक्तभेदाः इति षड्रसाः भवन्ति। षड्रसा भवति इयं निर्मितिः, ब्रह्मणः निर्मितिः षड्रसा। परन्तु न च हृद्यैव तैः षड्रसैः सा हृद्या इति वक्तुं शक्यते वा? हृद्या न भवति। नाम षड्रसाः अपि सर्वेषां कृते रुचिकराः भवन्ति वा? सर्वेषां यथा माधुर्यं मधुररसः
रुचिकरः तथा अम्ल किम् अथवा लवणरसः भवति वा? केषाञ्चन लवणमपि भवति, केषाञ्चन जनानां तु अम्लात्वं वा तथा किञ्चित् एते रसाः भवितुम् अर्हन्ति। परन्तु सामान्यतया सर्वेषां कृते सर्वे रसाः हृद्याः भवन्ति वा यदि प्रश्नः क्रियते तर्हि न भवति इत्येव उत्तरम् आयाति। तथा च संख्ययापि न्यूना वर्तते, षड्रसा एव भवन्ति, न च तैः हृद्या एव, तैः रसैः सा हृद्या न भवति। संख्ययापि न्यूनता एवं जनानाम् अभिरुचिः अपि अत्र तथा न वर्तते। तादृशी ब्रह्मणो निर्मितिः। इदं तु अयं यः विषयः इदानीम् उच्यते, अयं विषयः तु श्लोके नोक्तः। श्लोके तावत् कविभारत्याः एव विषये उक्तः। तत्र निर्मितिः तावत् कीदृशी वर्तते इति कारिकायाम् उक्त्वा तद्विलक्षणा भवति ब्रह्मणः सृष्टिः इति अत्र उच्यते। तथा च कवेः अभिप्रायः अस्ति उभयोः तौल्यं कर्तुमेव सः किं कृतवान्, कविभारत्याः विषये तावत् नीतिकृतनियमरहितां तादैक्यमयीम् इत्यादि शब्दानां प्रयोगः कविना कुतः कृतः इत्युक्ते सा सृष्टिः ब्रह्मणः सृष्टेः अपेक्षया भिन्ना विलक्षणा वर्तते इति सूचयितुम् अथवा ज्ञापनार्थमेव। अतः एव अत्र साक्षात् वृत्तौ तावत् ब्रह्मणः सृष्टिविषये आरम्भः कृतः। नीतिशक्त्या नियतरूपा सुखदुःखमोह स्वभावा परमान्वादि उपादान कर्मादि सहकारि कारणफलतन्त्रा षड्रसा न च हृद्देवतैः तादृशी ब्रह्मणो निर्मितिः निर्माणम् एतद्विलक्षणा तु। तर्हि ब्रह्मणः सृष्टिः या वर्तते, निर्माणं यद् भवति तद्विलक्षणा वर्तते कविवाङ् निर्मितिः। कवेः वाङ् निर्मितिः ब्रह्मणः निर्मित्यपेक्षया विलक्षणा, अत एव जयति। श्लोके कवेः भारती जयति इति उक्तं खलु। जयति इत्यस्य कः अर्थः? सर्वोत्कर्षेण वर्तते। जयति शब्दस्य यथा अत्र अस्माभिः युद्धं कृत्वा जयः पराजयः तथा अर्थो नास्ति। जयति नाम सर्वोत्कर्षेण वर्तते। क्वचित् अस्माभिः उच्यते खलु राम की जय हो, राजा की जय हो। तर्हि जयः इत्युक्ते सः किं सर्वदा युद्धं कुर्वन्नेव भवति वा? सर्वदा राजा युद्धं करोति वा? तर्हि सर्वदा जयः जयः इति खलु भारत माता की जय। तर्हि भारत माता किं युद्धं करोति वा अन्येन साकं? जय जय इत्यस्य कः अर्थः? जयः इत्यस्य कः अर्थः? सर्वोत्कर्षेण तस्याः स्थितिः सर्वापेक्षया उत्कृष्टतया स्यात् इति कृत्वा जय हो इति शब्दः। तर्हि जयशब्दस्य अत्र जयति इति शब्दस्य सर्वोत्कर्षेण वर्तते। सर्वोत्कर्षः इत्युक्ते कस्यापि किञ्चित् उत्कर्षः कथं ज्ञायते इति उक्ते अन्यस्य किम् अन्येन साकं तौल्यं करणीयं, तुलना कर्तव्या, कम्पारिसन् कर्तव्यं भवति। अत्र तथा तुलना कृता अस्ति तया साकं ब्रह्मणः सृष्ट्या साकं। कवेः वाङ् निर्मितिः उत्तमा वर्तते। कथम् उत्तमा भवति इति वक्तुं सः ब्रह्मणः सृष्ट्या साकं किं तुलनां करोति कविः आचार्यमठः। अतः एव जयति। तथा च कविवाङ् निर्मितिः तद्विलक्षणा वर्तते इति कृत्वा जयति, सा सर्वोत्कर्षेण भवति इति आगतम्। अनन्तरं तर्हि मङ्गलं तावत् त्रिविधम् इति अस्माभिः पठितं। क्वचित् नमस्कारः, क्वचित् आशीर्वादः, क्वचित् वस्तुनिर्देशः। अत्र वस्तुनिर्देशो नास्ति। कवेः भारती इति आरब्धं काव्यं नोक्तम् इदानीम्। अनन्तरं यदि कदाचित् तर्हि आशीर्वादो वा, आशीर्वादोपि नास्ति, जयति इति उक्तं। तर्हि नमस्कारो वा तदपि न ज्ञायते। अहं नमामि इति नोक्तवान्, अहं वन्दे इति नोक्तं। जयति भारती जयति, कवेः भारती जयति, सर्वोत्कर्षेण वर्तते, तावदेव उक्तम्। अतः अत्र आशीर्वादोपि न दृश्यते, नमस्कारोपि न ज्ञायते, एवं वस्तुनिर्देशः अपि नास्ति। तर्हि मङ्गलत्रयं खलु उच्यते, नाम मङ्गलं तावत् त्रिविधम् इत्येव उच्यते, कस्मिन् अन्तर्भवति इति कदाचित् पठितॄणां सन्देहो जायेत इति मत्वा अग्रे उच्यते जयत्यर्थेन च नमस्कारः आक्षिप्यते। जयति इति शब्देन नमस्कारः आक्षेपात् प्राप्यते।
तत् कथम् इति तां प्रत्यस्ति प्रणतः इति लभ्यते। नमस्कारः इत्यर्थः आक्षेपात् लभ्यते, तस्मात् कारणात् अहं तां प्रति प्रणतः अस्मि इति अर्थः भवति। तेन च अस्मिन् पद्ये काव्यप्रकाशकारः कविवाचं नाम कवेः वाचम् अथवा कविभारतीं नमस्करोति, तथा च नमस्कारात्मकम् इदं मङ्गलं पद्यम् इति ज्ञायते। तत् कथम् इति अग्रिमकक्षायां पश्यामः। नीतिकृतनियमरहितां भावयितुमयीं नमैव भवतीं